मातं ग्रामक्षेमात्तं सकलजीवराशिष्टैश्वर्यकृपाकटाक्षित्यत्तमाकोणायं कमलालुञ्ज शुक्रवारे श्रीसुक्तासनं विदुषेन्भावं मरिः हिरण्यवर्णामरिणीं शृण्वत्तदां चन्द्रां रण्महीं लक्ष्मीं छादवेदो माभा तामझादवेदो लक्ष्मीमनगामीः मिष्यामरण्यं देयं कामश्वं पुरुषाणहं स्वपूर्वामृतमत्याहं स्तिनादप्रमोदिनी श्रियं देवे वक्महे श्रीमादेवी जिददाहं कांसोऽस्मिन्न प्राहारा आत्रां ज्वलन्तीं दर्पयन्तीं वक्मे स्तां वक्मर्णां भव्ये श्रियं चन्द्रां प्रभासां शशां ज्वलन्तीः श्रियं लोकधारां तां वक्मनीं शरणमहं प्रपद्ये लक्ष्मीन सदां त्वं आदित्यवर्णे वृषभां दशान्दमायान्दराख्या लक्ष्मीः उपितमां देवसकृतिं सह प्रादुर्भक्तं ददातु मे शुद्धिवासामलां ज्येष्ठां लक्ष्मीं नाशाबोधं सर्वं विग्रहात् गन्धद्वारां दुरादर्शानुत्तपुष्टान्तरिक्षणीं ईश्वरीकुं सर्वभूतानां त्वामिव त्वये श्रियं मनः कामागुतिं वासः सत्यमहिमये वृषणां रूपण्यश्रेदां सह कर्तमेण प्रजाबुधामयि सम्भकर्तमा श्रियं वासय मे गुडे मातरं पद्मालिं आभाषक्ले वशमे गृहे निषदेवी माधवशुभाषुले आत्रां मुष्टिं मुष्टिं पद्मालिं चन्द्रां हिरण्महीं लक्ष्मीं जातवेदो मापः आत्रामष्कन्मुष्टिं स्वर्णामे मालिं सूर्यां हिरण्महीं लक्ष्मीं जातवेदो मापः तामजातवेदो लक्ष्मीमनगामिनीं निश्यां हिरण्यं प्रबोधं कावोदाश्वश्वानन्देयं पुरुषाणहं पद्मप्रिये पद्मनि पद्मस्ते पद्मालये पद्मायदाक्षे विश्वप्रिये विष्णुमनोनुकूले तत्पादमये सन्निधत्वाः श्रेयजास्यान् श्रियमय ददातु श्रियं वसानामृतं भजन्ति सत्यसंयुक्तं श्रेयदक्ष्यं ददाति सन्दत्तं शावत्कृतं सन्दत्तं सन्ध्येदेव यहेवं वेदाः शिवस्कोङ्गु ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् कावेरुदीचक्राहर्वात् कोणनायकियाय मङ्गलायै नमः अडैत्तवाळ्पवल् कटाक्षमिन्द्रुम्